श्री गणेशाय नमः। बुध कवचम। अस्य श्री बुध कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, बुधो देवता, बुधप्रीत्यर्थं जपे विनियोगः। बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः, पीताम्बरधरः पातु पीतमाल्यानुलेपनः, कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा, नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः, घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम, कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः, वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः, नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः, जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः, पादौ मे बोधनः पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुखदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः, पीताम्बरधरः पातु पीतमाल्यानुलेपनः, कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा, नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः, घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम, कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः, वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः, नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः, जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः, पादौ मे बोधनः पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुखदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः, पीताम्बरधरः पातु पीतमाल्यानुलेपनः, कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा, नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः, घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम, कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः, वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः, नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः, जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः, पादौ मे बोधनः पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं। सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनम्। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम्। आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनम्। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनम्। बलप्रवर्धनम्। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः। पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा। नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय। घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः। वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधर कुङ्कुमस्य समद्युतिः। पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा। नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिय। घ्राणं गन्धप्रिय पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विधो पुत्रो भुजौ पुस्तकभूषणः। वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घोऽखिलप्रदः। पादौ मे बोधना पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं। यः पठेच्छृणुयाद्वापि सर्वत्र विजयी भवेत्।